विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। दिव्यसुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवी शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरी। आत्मप्रदक्षिण नमस्कारान् समर्पयामि। चित्रमाच्छादयामि। चामराभ्यां वीजयामि। नृत्यं दर्शयामि। गीतं श्रावयामि। आन्दोलिकान् आरोहयामि। अश्वान् आरोहयामि। गजान् आरोहयामि। समस्तराजोपचार देवोपचार शक्त्योपचार भक्त्योपचार मंत्रोपचार तंत्रोपचार पूजा समर्पयामि। यस्य स्मृत्या नामोक्तिदः पूजा क्रियादिषु न्यूनं संपूर्ताय सद्यो वन्दे तमुच्युतं। नमस्कारं చెప్పండి। మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం तदस्तुते। अनया ध्यानवाहन श्रीसूक्त पूजा विधानेन ध्यानवाहनादि षोडशोपचार पूजा भवति। सर्वात्मिका सांगसपरिवार महाकाली महालक्ष्मी महासरस्वती देवता सुप्रीता सुप्रसन्ना वरदा भवतु। एतत्फलं परमेश्वरार्पणमस्तु। तत्सद्ब्रह्मार्पणमस्तु। व्रतं सुव्रतमस्तु। आचरित व्रतकल्पोक्त संपूर्ण सकल फलावाप्तिरस्तु।